Please like, share, and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः पुनीत त्रिपाठी। अथ वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी नवदिल्ल्यां संयुक्त अरब अमीरात देशस्य राष्ट्रपतिना शेख मोहम्मद बिन जायद अल नाह्यान इत्यनेन सह स्वीयाधिकारिकावासे प्रतिनिधिस्तरीया वार्ता कृता। अस्मिन् उपवेशने भारत यूएई देशयोः मध्ये अनेकेषु सन्धिपत्रेषु हस्ताक्षराणि जातानि। सभायाः परिणामानां विषये वार्ताहरान् सम्बोधयन् विदेश सचिवः विक्रम मिसरी इत्येषः अवदत् यत् सामरिक रक्षा सहभागितायै अन्तरिक्षस्य मूलसौकर्याणाम् अभिवृद्धये वाणिज्यीकरणाय च सन्धिपत्रेषु हस्ताक्षराणि जातानि। श्री मिसरी अवदत् यत् गुजरातस्य धोलेरा नगरे विशेष निवेश क्षेत्रस्य विकासे यूएई इत्यस्य सहभागितायै अपि सहमतिः अभवदिति। A letter of intent was signed on the UAE's participation in the development of special investment region in Dholera in Gujarat. This is a mega partnership initiative that will look at the establishment of an international airport, a pilot training school, an MRO facility, a greenfield port, a smart urban township, as well as projects related to railway connectivity and energy infrastructure. IMF इति अन्ताराष्ट्रिय मुद्राकोषेण 25,200,000 भारतस्य आर्थिक वृद्धि परिमितेः अनुमानं संवर्ध्य 0.3% कृता अस्ति। विश्व आर्थिक परिदृश्यस्य वार्तायां IMF कोषेण प्रोक्तं यत् वर्तमान वित्तवर्षस्य चतुर्थ्यां त्रैमासिक्यां सुदृढ आर्थिक गतिकारणेन एतत् संशोधनं कृतमस्ति। स्विट्जरलैंड देशस्य दावोस मध्ये विश्व आर्थिक मंचस्य 56 वार्षिकं सम्मेलनं प्रारभते। एतस्मिन् सम्मेलने 300तोऽप्यधिकाः वैश्विकाः नेतारः प्रतिभागितां कुर्वन्ति। भारतादपि शताधिकाः सीईओ अधिकारिणः बृहत् प्रशासनिकं प्रतिनिधिमण्डलीयं दलं 5 दिवसीय सम्भाषणोपवेशने सम्मिलितमस्ति। शिखर सम्मेलनस्य उद्घाटने दिने महाराष्ट्र सर्वकारेण $73.1 बिलियन प्रायः 5.14 लक्षकोटिरूप्यकाणां निवेश सहमतिपत्रं प्राप्तम्। भाजपेति दलस्य कार्यकारी अध्यक्षः नितिन नवीनः दलस्य नूतनः राष्ट्रियः अध्यक्षः निर्वाचितः। भाजपेति दलस्य राष्ट्रिय निर्वाचनाधिकारिणा डॉक्टर के लक्ष्मणेन घोषितं यत् भाजपेति दलस्य राष्ट्रिय अध्यक्ष पदस्य कृते केवलं श्रीनवीनस्य नाम एव प्रस्तावितम्, परञ्च तस्य नूतन राष्ट्रिय अध्यक्षरूपेण निर्वाचनस्य औपचारिक घोषणा अद्य भविष्यति। कृषि कृषक कल्याण मंत्रिणा शिवराज सिंह चौहानेन कांग्रेस दलम् अधिक्षिप्तं यत् विकसित भारत जीरामजी अधिनियमस्य प्रकरणे कांग्रेस दलं देशवासिषु भ्रान्तिं जनयति। नवदिल्ल्यां चौहानवर्यः प्रतिपादयत् यत् मनरेगा योजनायाः अन्तर्गतं कांग्रेस दलेन प्रदत्ताः आधिकारिक केवलं कर्गदेषु एव निजम् अस्तित्वं धारयन्ति स्म, वास्तविक धरातले नासीत् अस्तित्वं तेषाम्। 100 दिन के बजाय 125 दिन के काम की गारंटी अगर दी है तो विकसित भारत जी राम जी योजना के अंतर्गत दी गई है और केवल काम का अधिकार नहीं दिया है। 15 दिन के अंदर बेरोजगारी भत्ता देना पड़ेगा, उसका कागजी नहीं पुख्ता इंतजाम किया है। डिसएंटाइटलमेंट के क्लास को ही हटा दिया। आपने कागज पर अधिकार दिया था, हमने जमीन पर उसको मजबूत करने का काम किया है। ये कानून पूरे देश में एक साथ लागू होगा, कोई भी ग्राम पंचायत इसके दायरे के बाहर नहीं रहेगी। रक्षामन्त्रालयेन प्रतिपाद्यते यत् एतस्मिन् वर्षे नवदिल्ल्यां कर्तव्यपथे आयोक्ष्यमाणं 77तमं गणतन्त्रदिवसीयं सैन्यप्रयाणम् अवलोकयितुं प्रायः 10,000 मिताः विशिष्टातिथयः अतिथयः च आमन्त्रिताः सन्ति।
एतेषु अतिथिषु आयसर्जने जीविकासर्जने च उत्कृष्टकार्यकर्तारः श्रेष्ठाः नवान्वेषकाः स्टार्टअप प्रतिनिधयः स्वयं सहायता समूहानां सदस्याः विभिन्नानां सर्वकारीययोजनानाम् उत्कृष्टलाभार्थिनः च समाविष्टाः सन्ति इति वार्ताः।